स्वावलंबनं किं लज्जास्पदम्। ईश्वरचंद्र विद्यासागरः वंगप्रदेशस्य ख्यातः समाजसेवकः आसीत्। समाजदोषान् परिष्कर्तुं यतमानः सः स्वयं सामान्यजीवनं यापयति स्म। एकवारं सः कोलकत्तातः रेलयानेन ग्रामान्तरं गतः। तत्र कस्यचित् समारोहे तेन प्रमुखातिथित्वेन भाषणं करणीयम् आसीत्। सः रेलयानतः अवतीर्णः। नातिदूरे कोऽपि युवकोऽपि अवतीर्णः। सः स्वस्य यानपेटिकां नेतुं भारवाहकस्य प्रतीक्षां कुर्वन्नासीत्। कञ्चित्कालम् ईश्वरचन्द्रः तं पश्यन् ज्ञातवान् यत् सः युवकः स्वस्य यानपेटिकां स्वयमेव नेतुं नेच्छति स्म। ईश्वरचन्द्रः तस्य यानपेटिकां नेतुम् इष्टवान्। ईश्वरचन्द्रः निष्काञ्चनः कोऽपि स्यात् इति मत्वा सः युवकः तस्य हस्ते यानपेटिकां दत्तवान्। वस्तुतः सः ईश्वरचन्द्रस्य भाषणं श्रोतुमेव तत्रागतः आसीत्, किन्तु प्रत्यक्षरूपेण तं न जानाति स्म। अतः सः ईश्वरचन्द्रस्य सेवां स्वीकृतवान्। स्थानकात् बहिरागत्य अश्वयानमारूढः। ईश्वरचन्द्रः यानपेटिकां याने स्थापयित्वा तथा सेवामूल्यं सविनयम् अस्वीकृत्य स्वस्य निवासं पादाभ्यामेव गतः। सायंकाले सभायां प्रमुखातिथिं दृष्ट्वा सः युवकः नितरां चकितः लज्जितश्च। प्रमुखातिथिः एव भारवाहकरूपेण तस्य यानपेटिकां नीतवान् आसीत्। सभासमाप्त्यनन्तरं युवकः वारं वारं ईश्वरचन्द्रस्य क्षमायाचनां कृतवान्। ईश्वरचन्द्रः स्वहास्यवदनेन तस्य सान्त्वनं कृतवान्। अनेन सः युवकः एकं पाठं पठितवान् यत् स्वस्य कार्यं स्वयमेव करणीयम्, न तेन कोऽपि अवमानः। का लज्जा स्वावलम्बने।